अस्य श्रीशनैश्चरसहस्रनामस्तोत्रमहामन्त्रस्य काश्यपर्षिः अनुष्टुप्छन्दः शनैश्चरो देवता शं बीजम् नं शक्तिः मं कीलकम् शनैश्चरप्रसादसिद्ध्यर्थे जपे विनियोगः। शनैश्चराय अङ्गुष्ठाभ्यां नमः। मन्दगतये तर्जनीभ्यां नमः। अधोक्षजाय मध्यमाभ्यां नमः। सौरये अनामिकाभ्यां नमः। शुष्कोदराय कनिष्ठिकाभ्यां नमः।